पार्वतीप्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ गजराजस्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायक। उत्तिष्ठ गिरिजापुत्र जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि। त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजात कुपोद्भवाद्भुतविलास स्वयम्भुमूर्ते। श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेलवनशोभितपुष्टिगात्र क्षीराब्धिषिक्तशुभविग्रहतत्त्वमूर्ते। दिव्याङ्गमूषिकसुवाहनमोदरूप श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज। प्राचीदिशाम्बरमिदं रविकान्तिनिष्टं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा सुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलाकणानपि सङ्गृहीत्य। प्रभातवायुरिह यास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त श्रीकण्ठमानसमुदाकरमोदरूप। कैलासशैलशिखरस्थितबालबानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दुर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजानविधौ च सुसज्जितानि। नित्यार्चनोत्सुकमदोत्कटवारणास्ये श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्यरूप कूटस्थतत्त्वमिदमेव हि बोधनेन। त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाख्यमुनुसन्नितसच्चरित्र वासिष्ठगृत्स्यमदमुख्यऋषीश्वरीड्य। वेदोक्तदेवगणमन्त्रगणानिनाद श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराजा त्वं ब्राह्मणस्पतिरतिप्रकटीकृतोऽसि। आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेवपरिकीर्तितवेदपाठ त्वत्सूर्पकर्णकुहुरौ प्रविशन्ति देवा। श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवान् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्र प्रारम्भपूजनमिदं दयाय गृहीत्वा। सर्वाशुभानि परिनाशय सर्वपुत्र श्रीवल्लभेश भगवान् तव सुप्रभातम्। भानुदयेन न हि दृश्यति चन्द्रबिम्बं त्वत्फलदेशशशिरेव विभाति नित्यम्। सत्यस्वरूपनिगमागमसन्नुताङ्ग्रे श्रीवल्लभेश भगवान् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि। कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवान् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप। सर्वेश सर्वफलकारक सर्वमूर्ते। श्रीवल्लभेश भगवान् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जन दक्ष स्वामिन् तारुण्यविग्रहधनाधिफलप्रदायिन्। लावण्यमञ्जुलकलानित्वरञ्जितास्य हे विघ्ननाथ भगवान् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूजा गान्धर्वगानपरिवर्तितनादमूर्ते। गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयाच्युतयोगमूर्ते त्वमादिदेवमनुचिन्त्य तरन्ति भक्ताः। रागादिदोषपरिहारकवेदवेद्या हे विघ्ननाथ भगवान् तव सुप्रभातम्। लक्ष्यादिशक्तियुतशक्तिगणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि। तन्त्राधिभिरुत्ननतेष्टदवल्लभेश हे विघ्ननाथ भगवान् तव सुप्रभातम्। नागोपवीतधरनाथ विनोदचित्ता नागास्य नासितमहाज्ञनतानुरक्ता। आनन्दतुन्दिलतनो बहिरान्तरास्ता हे विघ्ननाथ भगवान् तव सुप्रभातम्। भद्रे भव्रक्तनवभद्रदा भद्रतेज रुद्रप्रियात्मज मदद्रवशक्तियुक्ता। अद्रीसजा मधुरवत्सलता निधाना हे विघ्ननाथ भगवान् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायका बुद्धिदायिन् विघ्नाद्रिवज्रपरिपूज्य चतुर्थिकाले। भद्रं पदं दिशसि भक्तगणनार्थितोऽसि हे विघ्ननाथ भगवान् तव सुप्रभातम्। बालादिभव्यबहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वफलप्रदोऽसि। त्वन्नाम दिव्यमणिरस्ति जगत्थिताय हे विघ्ननाथ भगवान् तव सुप्रभातम्। हे काणिपाकगणराट् तव सुप्रभातम्। ये मानवान् प्रतिदिनं प्रपठन्ति भक्त्या तानेकविसन्ति कुलान् परिपालयत्वम्। इदन्ति वदन्ति विबुधः करुणार्धचित्ता। ॐ पार्वतीप्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ गजराजस्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायक। उत्तिष्ठ गिरिजापुत्र जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि। त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कुपोद्भवाद्भुतविलास स्वयम्भुमूर्ते। श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेलवनशोभितपुष्टिगात्र क्षीराब्धिषिक्तशुभविग्रहतत्त्वमूर्ते। दिव्याङ्गमूषिकसुवाहनमोदरूप श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज। प्राचीदिशाम्बरमिदं रविकान्तिनिष्टं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा सुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलाकणानपि सङ्गृहीत्य प्रभातवायुरिह यास्यति सेवनाय। श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त श्रीकण्ठमानसमुदाकरमोदरूप कैलासशैलशिखरस्थितबालबानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दुर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजानविधौ च सुसज्जितानि नित्यार्चनोत्सुकमदोत्कटवारणास्ये श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्यरूप कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाख्यमुनुसन्नितसच्चरित्र वासिष्ठगृत्स्यमदमुख्यऋषीश्वरीड्या वेदोक्तदेवगणमन्त्रगणानिनादा श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराजा त्वं ब्राह्मणस्पतिरतिप्रकटीकृतोऽसि आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेवपरिकीर्तितवेदपाठ त्वत्सूर्पकर्णकुहुरौ प्रविशन्ति देवा श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवान् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्र प्रारम्भपूजनमिदं दयाय गृहीत्वा सर्वाशुभानि परिनाशय सर्वपुत्र श्रीवल्लभेश भगवान् तव सुप्रभातम्। भानुदयेन न हि दृश्यति चन्द्रबिम्बं त्वत्फलदेशशशिरेव विभाति नित्यम् सत्यस्वरूपनिगमागमसन्नुताङ्ग्रे श्रीवल्लभेश भगवान् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवान् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप सर्वेश सर्वफलकारक सर्वमूर्ते श्रीवल्लभेश भगवान् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जनदक्षस्वामिन् तारुण्यविग्रहधनाधिफलप्रदायिन् लावण्यमञ्जुलकलानित्वरञ्जितास्य हे विघ्ननाथ भगवान् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूजा गान्धर्वगानपरिवर्तितनादमूर्ते गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयाच्युतयोगमूर्ते त्वमादिदेवमनुचिन्त्य तरन्ति भक्ताः रागादिदोषपरिहारकवेदवेद्या हे विघ्ननाथ भगवान् तव सुप्रभातम्। लक्ष्यादिशक्तियुतशक्तिगणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि तन्त्राधिभिरुत्ननतेष्टदवल्लभेश हे विघ्ननाथ भगवान् तव सुप्रभातम्। नागोपवीतधरनाथ विनोदचित्त नागास्य नासितमहाज्ञनतानुरक्ता आनन्दतुन्दिल तनो बहिरान्तरास्ता हे विघ्ननाथ भगवान् तव सुप्रभातम्। भद्रे भव्रक्त नवभद्रदा भद्रतेज रुद्रप्रियात्मज मदद्रवशक्तियुक्ता अद्रिसजा मधुरवत्सलता निधाना हे विघ्ननाथ भगवान् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायका बुद्धिदायिन् विघ्नाद्रिवज्रपरिपूज्य चतुर्थिकाले भद्रं पदं दिशसि भक्तगणनार्थितोऽसि हे विघ्ननाथ भगवान् तव सुप्रभातम्। बालादिभव्य बहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वः फलप्रदोऽसि त्वन्नाम दिव्यमणिरस्ति जगत्थिताय हे विघ्ननाथ भगवान् तव सुप्रभातम्। हे काणिपाकगणराट् तव सुप्रभातम्। ये मानवान् प्रतिदिनं प्रपठन्ति भक्त्या तानेकविसन्ति कुलान् परिपालयत्वम् इदन्ति वदन्ति विबुधः करुणार्धचित्ता। ॐ पार्वतीप्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ गजराजस्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायका उत्तिष्ठ गिरिजापुत्रा जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कुपोद्भवाद्भुतविलास स्वयम्भुमूर्ते श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेलवनशोभितपुष्टिगात्र क्षीराब्धिषिक्तशुभविग्रहतत्त्वमूर्ते दिव्याङ्गमूषिकसुवाहनमोदरूप श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज प्राचीदिशाम्बरमिदं रविकान्तिनिष्टं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा सुभतरङ्गसुबाहुदत्ता सुस्निग्धशीतलाकणानपि सङ्गृहीत्या प्रभातवायुरिह यास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त श्रीकण्ठमानसमुदाकरमोदरूप कैलासशैलशिखरस्थितबालबानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दुर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजानविधौ च सुसज्जितानि नित्यार्चनोत्सुकमदोत्कटवारणास्ये श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्यरूप कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुत्कलाख्यमुनुसन्नितसच्चरित्र वासिष्ठगृत्स्यमदमुख्यऋषीश्वरीड्या वेदोक्तदेवगणमन्त्रगणानिनादा श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराजा। त्वं ब्राह्मणस्पतिरति प्रकटीकृतोऽसि। आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेव परिकीर्तितवेदपाठ त्वत्सूर्पकर्णकुहुरौ प्रविशन्ति देवा। श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवान् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्र प्रारम्भपूजनमिदं दयाय गृहीत्वा सर्वाशुभानि परिनाशय सर्वपुत्र श्रीवल्लभेश भगवान् तव सुप्रभातम्। भानुदयेन न हि दृश्यति चन्द्रबिम्बं त्वत्फलदेशशशिरेव विभाति नित्यम्। सत्यस्वरूपनिगमागमसन्नुताङ्ग्रे श्रीवल्लभेश भगवान् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि। कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवान् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप। सर्वेश सर्वफलकारक सर्वमूर्ते श्रीवल्लभेश भगवान् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जनदक्षस्वामिन् तारुण्यविग्रहधनाधिफलप्रदायिन् लावण्यमञ्जुलकलानित्वरञ्जितास्य हे विघ्ननाथ भगवान् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूजा गान्धर्वगानपरिवर्तितनादमूर्ते गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयाच्युतयोगमूर्ते त्वमादिदेवमनुचिन्त्य तरन्ति भक्ताः। रागादिदोषपरिहारकवेदवेद्या हे विघ्ननाथ भगवान् तव सुप्रभातम्। लक्ष्यादिशक्तियुतशक्तिगणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि। तन्त्राधिभिरुत्ननतेष्टदवल्लभेश हे विघ्ननाथ भगवान् तव सुप्रभातम्। नागोपवीतधरनाद विनोदचित्त नागास्य नासितमहाज्ञनतानुरक्ता आनन्दतुन्दिलतनो बहिरान्तरास्ता हे विघ्ननाथ भगवान् तव सुप्रभातम्। भद्रेभव्रक्तनवभद्रदा भद्रतेज रुद्रप्रियात्मजमदद्रवशक्तियुक्ता अद्रिसजा मधुरवत्सलता निधाना हे विघ्ननाथ भगवान् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायका बुद्धिदायिन् विघ्नाद्रिवज्रपरिपूज्य चतुर्थिकाले भद्रं पदं दिशसि भक्तगणनार्थितोऽसि हे विघ्ननाथ भगवान् तव सुप्रभातम्। बालादिभव्यबहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वफलप्रदोऽसि। त्वन्नाम दिव्यमणिरस्ति जगत्थिताय हे विघ्ननाथ भगवान् तव सुप्रभातम्। हे काणिपाकगणराट् तव सुप्रभातम्। ये मानवान् प्रतिदिनं प्रपठन्ति भक्त्या तानेकविसन्ति कुलान् परिपालय त्वम्। इदन्ति वदन्ति विबोधः करुणार्धचित्ता।